व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरभृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपुटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। यथा भवन्तः जानन्ति साम्प्रतं तृतीयाध्यायस्य तृतीयपादस्य विचारः प्रचलति। अद्य अकर्तरिचकारके संज्ञायाम् इति सूत्रस्य व्याख्यानं भवति। एतस्य सूत्रस्य व्याख्यानं काशिकाकारः काशिकाग्रन्थे कथं करोति तावत् पूर्वं विचार्यते, अनन्तरं भाष्यदृष्ट्या विचारः भवति। एतस्य सूत्रस्य विषये काशिकाकारः कथयति कर्तृवर्जिते कारके संज्ञायां विषये धातोः घञ् प्रत्ययः भवति। यथा प्राप्स्यन्ति तं प्रासः, प्रसीव्यन्ति इति प्रसेवः अत्र एवं वर्तते। प्रपूर्वक असधातोः घञ् प्रत्यय कृदस्यति प्रासः इति वदति प्रास्यन्ति तं प्रासः, अत्र कर्मणि घञ् प्रत्ययः एवं प्रसीव्यन्ति तं प्रसेव अत्रापि कर्मणि घञ् प्रत्ययः। आहरन्ति तस्मात् रसम् इति आहारः, अत्र अपादाने घञ् प्रत्ययः एवं एव मधुराहारः तक्षशिलाहारः एवं वर्तते। अकर्तरि इति कथनस्य किं तात्पर्यम् इति विषये अत्र भाष्यकार काशिकाकारः प्रतिपादयति। मिषत्यसौ मेषः, तो मिषत्यसौ मेषः अत्र मिषधातोः अच प्रत्ययार्थ अण प्रत्ययः भवति। संज्ञायाम् इति किम् एवं क्षम्यताम्, अत्र मिषत्यसौ मेषः पचाद्यच् इति अच प्रत्ययः वर्तते। संज्ञायाम् इति किं कर्तव्यः कटः, अत्र संज्ञायां नास्ति इति कृत्वा अत्र क्रीधातोः तव्यत् प्रत्ययः वर्तते भावे एव। तत्र चकारः संज्ञा व्यभिचारात्, अकर्तरि च इत्यत्र यः चकारः वर्तते सः तत्र संज्ञा व्यभिचारात्। संज्ञा व्यभिचारार्थ इत्युक्ते अत्र एवं अत्र भवति यत् क्वचित् असंज्ञायामपि भवति इति कृत्वा अत्र संज्ञाग्रहणं कृतं वर्तते। चकार यत्र वर्तते संज्ञा व्यभिचारः। को भवतः दायः दत्तः, अत्र दायः इति भवति दत्तः इति भवति। यदा घञ् प्रत्ययः तदा दायः, यदा तत्र ता प्रत्ययः तदा दत्तः भवति। को भवता लाभः लब्धः एवं अत्रापि तथा बोध्यम्। कारग्रहणं पर्युदासे न कर्तव्यम्, तत्क्रियते प्रसज्य प्रतिसेव समासो अस्ति इति ज्ञापनार्थम् आदेश उपदेशेषीति इति इत उत्तरं भावे कर्तरिकारके इति द्वयमपि अनुवर्तते। अर्थात् अत्र अकर्तरि इत्यत्र यः अत्र नय वर्तते स पर्युदासार्थे नास्ति। कारग्रहणं पर्युदासे न कर्तव्यं, तत्क्रियते प्रसज्य प्रतिषेधे। प्रसज्य प्रतिषेधेऽपि समासः अस्ति इति ज्ञापनार्थं। यथा आदेशूप से अशिति, अत्रापि अशिति इत्यत्र यथा समासः वर्तते। इतः उत्तरं यानि उत्तरकाले पठितानि यानि सूत्राणि सन्ति तत्र भावे इत्यस्य कर्तरिकारके इत्यस्य द्वयोः सूत्रयोः अनुवर्तनं भवति इति ज्ञापनार्थम् अत्र वर्तते। इत्थम् एतस्य सूत्रस्य विचारः काशिकाग्रन्थे विहितः वर्तते। अधुना भाष्ये दृष्टा विचारः क्रियते। भाष्ये तस्मिन् सूत्रे भूयान् विचारः आगतः। प्रथमम् एव तत्र अत्र
किंचित कथनं वर्तते कारग्रहणं किमर्थम् इति प्रश्नः। अयं प्रश्नः कथं समागतः हि तावद् विचारणीयं वर्तते यत् कारग्रहणं किमर्थम्। एतस्मिन् विषये कैयटः अतीव शोभनतया एतस्य व्याख्यानं विदधाति। सः कथयति अकर्तरिति पर्युदाशे कर्तृ सदृशस्य कारकस्य ग्रहणं विज्ञास्यते। प्रसज्य प्रतिषेधे वाक्यभेदेन संज्ञायां घय भवति कर्तरि न भवति इति प्रतिषेध विधि प्रतिषेधयोर्विधानात् भावे च पूर्वसूत्रेण विहितत्वात् संज्ञायां घय धात्वर्थ संबंधिनि कारके एव सामर्थ्यात् विज्ञास्यते इति कृत्वा अत्रयं भूतः प्रश्नः इति अत्र प्रश्नस्य आशयं कैयटः प्रकटितवान्। अत्र एतस्मिन् विषये वार्तिककारः वार्तिकं प्रस्तौति। स कथयति कारग्रहणम् अनादेशे स्वार्थविज्ञानात्, अर्थात् एतस्य पूर्वस्य प्रश्नस्य समाधानं प्रस्तौति। अत्र कारग्रहणं यत् क्रियते तस्य प्रयोजनं वर्तते अनादेशे स्वार्थविज्ञानम्। अनादेशे अर्थात् अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति तद् यथा गुप्तजितिभ्यः कन् यावादिभ्यः गुप्तजितिभ्यः सन् यावादिभ्यः कन् इति। एवं इमेऽपि प्रत्ययाः स्वार्थेषु स्वार्थे मा भुवन् कारके यथा स्युः इत्येवम् अर्थमिदम् उच्यते। अर्थात् अत्र यत् कारके इति ग्रहणं कृतं वर्तते तस्य कारणम् इत्थमस्ति यत् यदा कश्चन निर्देशः न भवति तर्हि अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति अयं तत्र सिद्धान्तः। यदा गुप्तजितिभ्यः सन् इति सूत्रं वर्तते यावादिभ्यः कन् इति सूत्रं वर्तते, एतानि सूत्राणि एवं भूतानि सूत्राणि तत्र धातुभ्यः स्वार्थे प्रत्ययं विदधति। अत्रापि चेत् निर्देशः न स्यात् कारके इति तर्हि इमेऽपि प्रत्ययाः स्वार्थे भवेयुः ते स्वार्थे मा भुवन् इति धिया अत्र कारके इत्यस्य अधिकारः। अतः कारके इत्यस्य कथनम् अत्र वर्तते इत्थं भाष्यकारः समादधाति। किन्तु यः पूर्वपक्षी सः एतत् प्रयोजनं खण्डयति, कथयति नैतदस्ति प्रयोजनं। विहितः प्रत्ययः स्वार्थे भावे घञ् इति। विहितः प्रत्ययः स्वार्थे भवति भावे घञ् भवति। यतो हि भावे इत्यस्य अधिकारः पूर्वं वर्तते तस्मिन् अधिकारे तत्र धातोः घञ् प्रत्ययः भावे भवति इति कथनस्य आशय। भावे भेदम् अबुध्यमानः भावे भेदं, यतो हि भावः अत्र अनेकविधः। अयं पश्यति प्रश्न करते भावः नाम तत्र क्रियार्थः, भावः क्रियार्थः स्वार्थः इत्यतः इति मत्वा अत्र विहितः प्रत्ययः स्वार्थे भावे घञ् इति अनेन समादधाति। किन्तु अत्र एतस्मिन् विषये भाष्यकारः पुनः विचारयति। तेन अतिप्रसक्तम् इति कृत्वा नियमो विज्ञास्यते अकर्तरि संज्ञायामेव इति। अर्थात् अकर्तरि कर्तृभिन्ने संज्ञायामेव इति सामान्यतः कर्तरि सूत्र प्राप्त कर्तरि न भवति, किन्तु भावे तत्र संज्ञायामेव इति एव रूपेण कश्चन नियमः स्यात्। अत्र पुनः प्रश्नः भवति अस्ति चेत् इदानीं कश्चित् संज्ञाभूतः भावः यदर्थः विधि स्यात्। अर्थात् एवं भूतः संज्ञाभूतः भावः कश्चन वर्तते यत्र विधि स्यात् तस्मिन् विषये। अत्र एतद् विषये भाष्यकारः कथयति अस्ति इत्याह। अस्ति अर्थात् एवं भूतः प्रयोगः वर्तते यः संज्ञायामपि वर्तते। अथ च तत्र भावे घञ् विधानं वर्तते यथा आवाहः विवाहः। आवाह नाम कन्यायाः आनयनम्, कन्यायाः आनयनम् आवाह। और विवाहस्तु नयनम्, विवाह भवति नयनं, कन्यायाः पतिगृहे नयनं तत्र विवाह भवति, आनयनं च आवाह भवति। तो आवाह विवाह इति प्रयोगद्वयं भवति तत्र संज्ञा विषये घञ् प्रत्ययान्तत्वेन।
तर्हि कथं भवान् कथयति यत् संज्ञाभूताभावः यदर्थः विधि स्यात् कश्चित् अस्ति वा? उच्यते कैमर्थ्यान् नियमः भवति। किम अर्थम इति किमर्थम, किमर्थस्य भावः कैमर्थ्यात्, अर्थात् प्रयोजन निष्पादनाय तत्र नियमः भवति। विधेयं नास्ति इति कृत्वा, यदा विधेयं नास्ति तदा नियमः भवति। यतोहि एवं बहुताः तत्र ये तत्र शास्त्र विशेषाः सन्ति यत्र विधि दृश्यते किन्तु नियमः न भवति, तो प्राप्तस्य नियमः न भवति इति कृत्वा अपूर्व विधि न भवति। विधि केनचित् अन्येन सूत्रेण प्राप्तः तस्य नियमनम् अत्र क्रियते, एवं तत्र विचारः भवति। अतः अत्र विधेयं नास्ति कृत्वा अत्र नियमस्य विधेयं नास्ति कृत्वा इह चास्ति विधेयं, किन्तु अत्र किमस्ति? विधेयं वर्तते। अत्र किं विधेयमस्ति? अकर्तर्चकारके संज्ञायां घय विधेयः, अर्थात कर्तृभिन्नयकारके संज्ञायां घय विधेयः। तत्र अपूर्वः विधिः अस्तु नियमो वा अस्तु किं स्यात्? तत्र अपूर्वः विधिरस्तु नियमोऽस्तु किं स्यात् तत्र इति जिज्ञासायां भाष्यकारः समाधायति अपूर्व एव विधिर्भविष्यति न तु नियमः। अर्थात तत्र अपूर्व विधि है स्वीकरणीयः, नियमः न स्वीकरणीयः इत्यर्थः। अत्र एतस्मिन् विषये कैयटः कथयति अन्यथा भावे संज्ञायाम् इति एकमेव योगं कुर्यात् इत्यर्थः। योग विभागः यः कृतः भावे इति पृथक् सूत्रम्, अकर्तृकारके संज्ञायाम् इति पृथक् सूत्रम्, यः भूतः योग विभागः कृतः तेन ज्ञायते एतत् सूत्रं विध्यर्थमेव वर्तते। अत्र तत्र नियमार्थं नास्ति। तदेव तर्हि प्रयोजनं स्वार्थे मा भूत्, तदेव तर्हि अत्र प्रयोजनं स्वार्थे मा भूत्। स्वार्थे अर्थात् भावः अत्र तथा स्वार्थः नास्ति। प्रश्नः भवति ननु चोक्तं विहितः प्रत्ययः स्वार्थे भावे घञ् इति। अत्र भावः यः वर्तते स तत्र धात्वर्थः भावः एव वर्तते। तर्हि स्वार्थे भावे घञ् इति कथनं वर्तते तस्य किं तात्पर्यम् आयाति? एतस्य दूषणस्य अत्र समाधानं विदधाति भाष्यकारः। अन्यः स भावः बाह्यः प्रकृत्यर्थात्, अर्थात् अत्र यः भावः वर्तते सः भावः प्रकृत्यर्थात् बाह्यः, अर्थात् प्रकृत्यर्थे एतस्य अंतर्भावः न भवति। अनेन इदानीम् अभ्यन्तरे भावः स्यात्, अर्थात् भावः द्विविधः, एकः प्रकृत्यर्थः, अपरः तत्र भिन्नः वर्तते सत्त्वभावम् आपन्नः। अत्र कृतविहितः भावः सत्त्वद्रव्यवत् प्रकाशते इति कथनं वर्तते भाष्यकारस्य। अपरः भावः तत्र साध्यमानरूपः धातुवाच्यः अभ्यन्तरः, अर्थात् भावः द्विविधः, कृदुक्तः भावः, तिङ्गुक्तः भावः। तिङ्गुक्तः भावः साध्यमानरूपः धातुवाच्यः अभ्यन्तरः। अत्र कृदुक्तः यः भावः सत्त्वभावम् आपन्नः वर्तते इति भेदः। तो यः भावः भावे इति सूत्रे तत्र तिङ्गा अभिहितः भावः यः वर्तते स तत्र असत्त्वभूतः भावः वर्तते, किन्तु यः कृदभिहितः भावः यः वर्तते सः सत्त्वभूतः भावः वर्तते। तो सत्त्वभूतः भावः कृदभिहितः, असत्त्वभूतः भावः तत्र तिङ्गा अभिहितः वर्तते। एवं अत्र साध्यरूपः भावः धातुवाच्यः अभ्यन्तरः, कृदभिहितः सत्त्वभावम् आपन्नः भावः अत्र तत्र बाह्यः। तो एवं भूतः उभयोः भावयोः भेदः वर्तते। अयं भेदः सम्यक्तया सार्वधातुके यक इति सूत्र व्याख्यानावसरे सम्यक्तया प्रतिपादितः वर्तते। तत्र अधिक जिज्ञासुभिः
एतस्य सार्वधातुक सूत्रस्य भाष्यस्य यद् व्याख्यानम् अनेन जनेन विहितं तत् यूट्यूब मध्ये द्रष्टव्यं भवति। अग्रे तावत् अत्र पुनः विचारः भवति कः पुनः अनयोः भावयोः विशेषः, अर्थात बाह्यः यः भावः यश्च अभ्यन्तरः भावः उभयोः कः विशेषः उच्यते उक्तः भावभेदः भाष्ये, अर्थात भाष्ये तत्र अर्थात सार्वधातुक सूत्रस्य भाष्ये अयं भेदः सम्यक्तया प्रतिपादितः वर्तते यथा पूर्वम् अस्माभिः सूचितम्। अत्र एकः प्रश्नः भवति, भाष्यकारः स्वयमेव कथं कथयेत् उक्तः भावभेदः भाष्ये इति, तर्हि एतद् वचनं भाष्यकारस्य वा वर्तते कस्यचित् अन्यस्य वर्तते इति प्रश्नः जागर्ति। एतस्य समाधानम् अत्र नाउद्योतकारः नागेशः प्रतिपादयति। शङ्कित्रतिरिक्तस्य छात्रस्य वाक्यम् इत्येके भगवतः एव इत्यन्ये, अर्थात यतो यदा भाष्यलेखनं समजायत तस्मिन् समये अनेके छात्राः मध्ये मध्ये प्रश्नं कुर्वन्ति स्म, कदाचित् कश्चन छात्रः समाधानम् अपि ददाति स्म इति ज्ञायते। एतस्मिन् विषये भाष्येपि एतादृशः विचारः प्रश्नोत्तरयोः वर्तते। अत एव अत्र नागेशः कथयति यः अत्र शङ्काकर्ता यः छात्रः वर्तते तद्रिक्तः कश्चन छात्रः सः तत्र यस्य स्मरणे वर्तते यतो हि भावविषये सार्वधातुके सूत्रे भाष्यकारेण प्रतिपादितं तद् विचार्य अत्र उक्तः भावभेदः भाष्ये इति उक्तवान् कश्चन छात्रः। पुनः तत्र अन्य इत्यनेन भगवतः एव इत्यन्ये इति उद्योतकारः पुनः वक्ति। अनेन ज्ञायते छात्रस्य भवतु नाम, परन्तु तत्रापि भाष्यकारस्य सम्मतिः वर्तते इति कृत्वा अत्र उक्तं भाष्ये इति भाष्यकथनमपि भाष्यकारीयम् एव इति वक्तुं शक्यते। यतो हि तस्मिन् ग्रन्थे यावान् भाष्यग्रन्थः वर्तते सर्वान् तत्र सर्वोऽपि भाष्यग्रन्थः भगवता भाष्यकारेण पतञ्जलिना एव विरचितः वर्तते कृत्वा चेत् अन्यत् वाक्यम् एतस्यात् तर्हि भिन्न रचितत्वमपि एतस्मिन् भवेत् इति कृत्वा नागेशभट्टः भगवतः एव इत्यन्ये इत्यनेन एतस्य विषये समाधानं स्वकीयं प्रस्तुतवान् नागेशभट्टः। अत्र अग्रे भाष्यकारः विचार्यते एतदपि नास्ति प्रयोजनम्, अर्थात कारकग्रहणस्य एतत् प्रयोजनं नास्ति। कथमिति अत्र अकर्तरि इति वर्तते। अकर्तरि कर्तृभिन्ने कर्तृके इति अत्र अर्थः स्यात्। कथं स्यात् तत्र एका परिभाषा वर्तते, नैव युक्तम् अन्य सदृशाधिकरणे तथा ह्यर्थगतिः, अर्थात न युक्तं यत्पदम् इव युक्तं यत्पदम् तत् स्वभिन्नं स्वसदृशं बोधयति। अतएव तस्मिन् विषये भाष्यकारः कथयति नैव युक्तं न युक्तं युव युक्तं च अन्यस्मिन् तत्सदृशे कार्यं विज्ञायते, अर्थात तद्भिन्ने तत्सदृशे कार्यं विज्ञायते। तथा ह्यर्थो गम्यते, यतो हि तथैव अर्थः तस्य प्राप्यते इत्यर्थः। अत्र यथा तत्र उदाहरणं प्रददाति, लौकिको उदाहरणं, यथा कश्चन कथयति अब्राह्मणम् आने, तो चेत् अत्र ब्राह्मणं न आने इत्यर्थः चेत् स्यात् तर्हि कमपि अन्यं जनम् आने इति स्यात् तर्हि किं भवति, लोष्टम् आनीय अपि स्वकार्यकर्तृत्वेन सः अभिमतः स्यात्, किन्तु एवं न भवति। ब्राह्मणम् आनय इत्युक्ते ब्राह्मण सदृशं ब्राह्मण भिन्नं पुरुषम् आनयति सः। क्षत्रियादिकं क्षत्रियम् आनयति, वैश्यं वा आनयति, शूद्रं वा आनयति। यतो हि तत्र वर्णत्वेन एते चत्वारः
तो ब्राह्मण वर्णः, क्षत्रिय वर्णः, वैश्य वर्णः, शूद्र वर्णः। ब्राह्मणाम आने इत्युक्ते तत्र क्षत्रियं वैश्यं आने इत्यपि भवितुमर्हति, तत्र क्षत्रियं वैश्यं शूद्रं कमपि एकम् आने इत्यपि भवितुमर्हति, किन्तु लोष्टं न आनीयते, अन्यथा नासौ लोष्टम् आनीय कृति भवति। एवं ह्यापि अकर्तरि इति कर्तृप्रतिषेधात् अन्यस्मिन् अकर्तरि कर्तृसदसे कार्यं विज्ञास्यते। प्रश्नः भवति तर्हि किञ्चान्यत् अकर्तरि कर्तृसदृशम् उच्यते कारकमिति भवति। तो एवं रीत्या पर्युदास लक्षणेन अत्र अकर्तरि इति पदेनैव कारक इत्यस्य अर्थस्य लाभात् कारक इति ग्रहणं न करणीयम् इत्यर्थः। इति समाधानं भवति। एतस्मिन् विषये भाष्यकारः कथयति भवतु नाम यदा इत्थं वर्तते उत्तरार्थं तर्हि कारकग्रहणं कर्तव्यं परिमाणाख्यां सर्वेभ्यः एतेषु सूत्रेषु कारके इत्यस्य अनुवर्तनं स्यात् इति कृत्वा अत्र कृतं वर्तते। इयमाभूत् एका तिलोच्छ्रुतिः द्वे श्रुति अत्र यतोहि अत्र उत्पूर्वक अत्र तत्र श्री धातुः अत्र तिन् प्रत्ययः तिलोच्छ्रुतिः एवं द्वे श्रुतिः अत्र एवं भवति। अत्र घायनुक्रमणम् अच् अप विषये अवचने स्थित प्रत्ययानामपि अपवाद विज्ञानात् इति वक्ष्यते। अत्र किं भवति यद्यपि भावे अत्र उत्पूर्वक श्री धातोः अत्र अप प्रत्ययस्य अच् प्रत्ययस्यात् प्राप्तिर्भवति। तो घय अनुक्रमणम् अज विषये अप विषये अर्थात अच् प्रत्ययः अप प्रत्ययः इत्यपि वचने अत्र स्थित प्रत्ययानामपि तत्र अपवाद विज्ञानं भवति अर्थात् अबाधत्वात् तत्र तिन् प्रत्ययः भवति। तो एतद् यद् वार्तिकं वर्तते घायनुक्रमणम् अजब विषये अवचने स्थित प्रत्ययानामपि अपवाद विज्ञानम् इति यत् तन्न वक्तव्यं भवति। स्वयमेव तत्र तथा स्यात्। एतस्य विषये अत्र कैयटः समादधाति तेन परिमाणाख्यानं सर्वे इत्यनेन घय कारके भवति उत्तरार्थम् इति विषयः न तु भावे इति एको एका उत्तिलोच्छ्रुतिः द्वे श्रुति तत्र भावे घयः प्रसंगात् एतदर्थं घयः अनुक्रमणम् इति न वक्तव्यं भवति। अर्थात् तत्र पुनः तिन् प्रत्ययः भवति तेन श्रुतिः इति उच्छ्रुतिः इति रूपं सिद्ध्यति। भाष्यकारः कथयति एतदापि नास्ति प्रयोजनम् अत्रापि अकर्तरि इत्येव अनुवर्तिष्यते अर्थात् कारक इत्यस्य अनुवर्तनं न भवति अकर्तरि इत्यस्य अनुवर्तनं भवति। एतदर्थम् अत्र एतत् प्रयोजनं न वक्तुं शक्यते। पुनः अग्रे वार्तिककारः कथयति संज्ञाग्रहणानर्थक्यं च सर्वत्र घयः दर्शनात्। अत्र संज्ञाग्रहणम् एवं रूपेण अत्र कारक इत्यस्य प्रत्याख्यानम् अत्र भाष्यकारेण विहितम्। अत्र प्रश्नः जागर्ति यत् कारक इत्यस्य प्रत्याख्यानं भवति वा किम्? यद्यपि सामान्येन अकर्तरि इत्यनेन पर्युदास्य ग्रहणे तथा भवितुम् अर्हति, किन्तु चेत् अत्र प्रसज्य प्रतिषेधः स्वीक्रियेत तर्हि तत्र संज्ञायां कारके धातोः घय प्रत्ययः भवति कर्तरि न भवति इत्यर्थः स्वीकारेण कश्चन हानि अकर्तरि इत्यत्र समासस्य कथा स छान्दसत्वात् भवितुमर्हति तस्य तथा विषये तत्र कल्पनं कर्तुं शक्यते। अतः प्रत्याख्यानापेक्षया तेन रूपेण स्वीकारः आवश्यकः वर्तते। अग्रे भाष्यकारः संज्ञाग्रहणस्य प्रत्याख्यानं विदधाति कथयति संज्ञाग्रहणानर्थक्यं च सर्वत्र घयः दर्शनात्। यतो हि संज्ञाग्रहणस्यापि यत्र प्रयोजनं न वर्तते। कर्तृभिन्ने कारके असंज्ञा प्रयोगः दृश्यते। किं कारणं सर्वत्र घयः दर्शनात् संज्ञामपि घयः दृश्यते। को भवतः लाभः लब्धः को भवतः दायः दत्तः एवं रूपेण अत्र वर्तते
तर्हि संज्ञाग्रहणस्य प्रयोजनं नास्ति। उच्यते यदि संज्ञाग्रहणं न क्रियते अतिप्रसंज्ञः स्यात् कृतः कटः इत्यत्र कार्यः कटः इत्यत्रापि प्राप्नोति। तदा उच्यते अतिप्रसंग इति चेत् अभिधानलक्षणत्वात् प्रत्ययः सिद्धम्। अर्थात चेत् तादृशः प्रयोगः लोके दृष्टः शास्त्रे दृष्टः स्यात् तर्हि सः प्रयोगः साधनीयः स्यात्। तेन कार्यः कटः इत्यपि भवितुमर्हति यथा कृतः कटः इति भवति, किन्तु एवं न, तथा प्रयोगः लोके न दृश्यते। अतः संज्ञायाम् इति कथनमपि उचितं नास्ति। अतिप्रसंग इति न किं कारणम् अविधानलक्षणत्वात् प्रत्ययसिद्धम्। अविधानलक्षणाः कृत्तद्धि समासः भवन्ति। अनविधानात् एवं भूतः कारः कटः इति प्रयोगः न भवितुमर्हति। एवं रूपेण संज्ञायाम् इत्यस्य प्रत्याख्यानम् अत्र विदधाति वार्तिककारः। एतस्मिन् विषये भाष्यकारः न किमपि कथयति। अनेन ज्ञायते भाष्यकारेणापि अभिमतः वर्तते असंग तत्र संज्ञायाम् इत्यस्य विषये। अत्र पूर्वं यथा भाष्यकारः अत्र कथितवान्, अग्रेपि तादृशः अन्यत्र विचारः वर्तते यत् अकर्तरि च कारके संज्ञा तत्र च ग्रहणं यत् कृतं वर्तते तेन क्वचित् इष्टस्थले असंज्ञायां भवति, सर्वत्र असंज्ञायां वा भवति एवं न कल्पनीयम्। तया रीत्या अत्र संज्ञायाम् इति ग्रहणमपि सार्थकं भवति, एतस्य प्रत्याख्यानं न भवति इति कृत्वा अतएव भाष्यकारः किं वक्तव्यमेतत् एवं अस्तु तर्हि इत्यादि रूपेण कश्चन विचारः अत्र न कृतः वर्तते। अतः संज्ञायाम् इत्यस्य प्रत्याख्यानं तद्दृष्ट्या न भवति, न च कारके इत्यस्य प्रत्याख्यानं भवितुमर्हति इति वक्तुं शक्यते। अग्रे तत्र सूत्रं वर्तते परिमाणाख्यायां सर्वेभ्यः। परिमाणाख्यायां सर्वेभ्यः इति सूत्रस्य पूर्वं कः अर्थः काशिका ग्रन्थे तत्र विहितः वर्तते तस्मिन् विषये विचारः भवति। अत्र परिमाणाख्यायां गम्यमानायाम् अर्थात् परिमाणार्थस्य गम्यमाने सर्वेभ्यः धातुभ्यः एवं नास्ति एवं तत्र एतस्मात् धातोः हेतु न सर्वेभ्यः धातुभ्यः गः प्रत्ययः भवति। यथा एकः तण्डुलः निश्चायः द्वौ शूर्पौ निष्पावौ अत्र तत्र निःपूर्वक चीचयने धातुः अत्र घः प्रत्ययः भवति। एवं अत्र निःपूर्वक पूय पावे तत्र धातोः अत्र पूय पवने धातोः अत्र घः प्रत्ययः भवति, तेन द्वौ शूर्पौ निष्पावौ एवं क्री वृक्षेपे धातोः द्वौ कारौ त्रयः काराः। अत्र सर्वग्रहणं किमर्थं वर्तते? सर्वग्रहणम् अपोपि बाधनार्थम्, अतः अप प्रत्ययस्यापि बाधनं भवति, न केवलम् अच प्रत्ययस्य। पुरस्तादन्यायेन हि अचबे बाधेत नाप, अर्थात् अत्र अच प्रत्ययस्य प्राप्तिर्वर्तते, अप प्रत्ययस्यापि प्राप्तिर्वर्तते, उभयोः बाधनं विदधाति एतत् सूत्रम्। परिमाणाख्यामिति किं? निश्चयः आख्याग्रहणं रूढ़ि निरासार्थम अर्थात रूढ़िरत्र न भवति, अतएव आख्याग्रहणं करोति। संज्ञामिति स्यात् तर्हि अत्र रूढ़िः स्यात्, आख्याग्रहणं करोति तथा तादृशः प्रयोगः भवति इत्यर्थः। तेन संख्यापि गृह्यते न प्रस्थाद्येव, संख्यापि तत्र गृह्यते केवलं प्रस्थाद्येव न गृह्यते परिमाणविषये। तो घयानुक्रमणम् अजपोर विषये स्थिर प्रत्यास्तु न बाध्यन्ते। तो घय अनुक्रमणम् अजपोर विषये स्त्री प्रत्यास्तु न बाध्यन्ते, यथा एका तिलोच्छ्रुति द्वे प्रसृति इत्यपि प्रयोगः भवति। दारजारौ कर्तरि लुक् च अत्र द्रिधातोः ज्रीधातोः अत्र दारयन्ति इति दारः, जरयन्ति इति जारः अत्र णिच् प्रत्ययः भवति, तेन अत्र णिलुक् सति अत्र दारः इति भवति, जारः इति भवति। अत्र एवं अत्र जरयन्ति इति अत्र जनि ज्रीष्क्नसुरञ्जो मन्ताश्च इति सूत्रेण मितां ह्रस्व इति ह्रस्वे सति जारयति इति जारयन्ति इति जारः एव न भवति, जरयन्ति इति जारः इत्येव रूपं भवति। इत्थम् अत्र समाधानं विचारश्च भाष्यका दृष्ट्या अत्र विहितः वर्तते एतस्य सूत्रस्य।
अत्र भाष्ये कीदृशः विचार इत्तावद् वयं विचारयामः। अत्रापि पूर्वम् अयमेव प्रश्नः भवति एतस्मिन् सूत्रे यथा परिमाणाख्यां सर्वेभ्यः इत्यत्र सर्वग्रहणस्य का आवश्यकता वर्तते, किं प्रयोजनं वर्तते सर्वग्रहणस्य। उच्यते सर्वेभ्यः धातुभ्यः घञ्यतः सात् अजपोरपि विषये अर्थात अच प्रत्ययस्य जब अप प्रत्ययस्य विषयेपि अत्र स्यात्। यतः एकः तण्डुल निचायः द्वौ शूर्प निष्पावौ अत्रापि स्यात्। एवं रूपेण अत्र अतएव अत्र कथितं वर्तते। वार्तिककारः कथयति सर्वग्रहणम् अनर्थकं परिमाणाख्याम् इति सिद्धत्वात्। परिमाणाख्याम् परिमाणार्थे वाच्ये धातोः तत्र घय प्रत्यय इत्यर्थे नैव सर्वं सिद्ध्येत सर्वग्रहणस्य आवश्यकता नास्ति इत्यर्थः। सर्वग्रहणार्थं किं कारणं परिमाणाख्याम् इति सिद्धत्वात्। परिमाणाख्याम् इत्येव घय सिद्धः अजौरपि विषये नार्थत्र सर्वग्रहणेन। अतः एतस्य सर्वग्रहणस्य नैरर्थक्यं वर्तते। एतस्मिन् विषये अत्र भाष्यकारः उत्तरं प्रस्तौति। अस्ति अन्यत् एतस्य वचने प्रयोजनम्। अर्थात् सर्वेभ्यः इति कथनस्य प्रयोजनं नास्ति। किं प्रयोजनं वर्तते? एकः पाकः, द्वौ पाकौ, त्रयः पाकाः। एवं रूपेण अत्र कर्मण्यपि घय भवति इति अनेन ज्ञायते। न पूर्वेणापि तत्सिद्धम् चेदुच्यते। पूर्वेणापि तत्सिद्धं वर्तते न भवतु न सिद्ध्यति। संज्ञायाम् इति पूर्वः योगः न चैषा संज्ञा। अत्र संज्ञायां तत्र पूर्वसूत्रे अत्र संज्ञा तत्र संज्ञायां लिखितं वर्तते अकर्तृ चकारके संज्ञाम्। एषा संज्ञा न संज्ञा नास्ति इति कृत्वा अत्र न भवति। तदा उच्यते प्रत्याख्यायते। तत्र पूर्वसूत्रे तु संज्ञाग्रहणं प्रत्याख्यातं तेन स्यात् तत्र अथापि क्रियते। उच्यते एवमपि न दोषः। अजपौ अपि संज्ञायामेव अच् प्रत्ययः अप्रत्ययः संज्ञायामेव भवति। तर्हि किं करणीयं भवति? उच्यते यदा अपवादः भवति तर्हि अपवाद समानदेशाः उत्सर्गाः भवन्ति इति नियमः वर्तते। यथा जातीयकः उत्सर्गः तथा जातीयकेन अपवादेनापि भवितव्यम् इति तात्पर्यं वर्तते। तर्हि चेत् तत्र अच प्रत्ययः अप प्रत्ययः संज्ञा विषये भवतः तर्हि एतत्सूत्रमपि संज्ञा विषयकं स्यात्। यतोहि अपवाद समानदेशाः उत्सर्गाः भवन्ति इति कृत्वा अत्रापि तथैव स्यात्। अतएव अत्र यथा जातीयक उत्सर्ग तथा जातीयकेन अपवादेनापि भवितव्यम्। उच्यते उत्तरार्थं तर्हि अत्र सर्वग्रहणमपि उत्तरार्थं वर्तते। इङश्च सर्वेभ्योऽपि यथा स्यात्। इङ प्रत्ययः सर्वेभ्यः स्यात्। एतस्मिन् विषये भवति। न चायम् इङः एक एव वण्ठरण्डाकल्पः वण्ठो मृतभार्यः। अत्र तात्पर्यमस्ति ननु चायम् इङः इङ एक एव। अत्र इङ तत्र एकः एव। तर्हि अत्र सर्वपर्यास सर्वग्रहणस्य अत्र किञ्चित् प्रयोजनं नास्ति इति वक्तुं शक्यते। यथा वण्ड रण्डाकल्पः तत्र वण्ड इत्यस्य अर्थः वण्डः अण्डः कल्पः। वण्ठः इत्यस्य तात्पर्यं भवति मृतभार्यः। वण्ठः मृतभार्यः। सर्वेषु साधनेषु यथा स्यात्। सर्वेषु साधनेषु नाम सर्वेषु कारकेषु यथा स्यात्। यथा उपेत्य अधीयते तस्मात् इत्युपाध्यायः। उपध्येते तस्मात् अत्र घय प्रत्ययः भवति। कस्मिन् अर्थे भवति? अत्र अपादानार्थे भवति। अस्मिन् अधीयते इत्यध्यायः। अत्र इङ पूर्व अधिपूर्वक इङ धातोः अत्र अधिकरणे घय प्रत्ययः भवति। तो अध्याय न्याय उद्याव संहार आधार आवाय एते सर्वे शब्दाः तत्र निपातनात् न भवन्ति। एतेषु तत्र अनेन सूत्रेण घय प्रत्यय कृते सत्येव एते शब्दाः सिद्ध्यन्ति इति कृत्वा एतस्य आवश्यकता वर्तते सर्वशब्दस्य कथनस्य। भाष्यकारः समादधाति एतदपि नास्ति प्रयोजनं क्रियते न्यास एव। एतदपि प्रयोजनं नास्ति तादृशः न्यासः क्रियते। तदा उच्यते उत्तरार्थं तर्हि वक्तव्यं कर्मव्यतिहारेण स्त्रियाम् इति सर्वेभ्यः यथा स्यात् इति कृत्वा एतस्य सूत्रस्य विषये अत्र
सर्वेभ्यः इति वक्तव्यं भवति। तदा उच्यते एतदपि नास्ति प्रयोजनं। कथं वक्ष्यते तत् अग्रे तत्र कथनं भवति कर्मव्यतिहारी स्त्रीग्रहणं व्यतिपाकार्थं। कर्मव्यतिहारी इति स्त्रीग्रहणं वर्तते, कर्मव्यतिहारेण च स्त्रियाम् इति स्त्रियाम् इति यत् कथनं वर्तते तत्र कर्मव्यतिहारे स्त्रीग्रहणं व्यतिपाकार्थं वर्तते। पृथग्ग्रहणं बाधकः बाधकबाधनार्थं वर्तते। पृथग्ग्रहणं तत्र बाधकस्य बाधनार्थं वर्तते। यथा व्यावचोरी व्यावचरी इति अत्र वि पूर्वक वि आंग पूर्वक अवपूर्वक चुर धातु अत्र इनोड प्रत्यय कृष्यते व्यावचोरी इति भवति। एवं वि पूर्वक आंग पूर्वक चर गति भक्षण इति सूत्रात्रापि इन प्रत्यय कृते व्यवचरी इति भवति। तो अत्र व्यवचोरी व्यवचरी इत्यर्थम इति अत्र कथितम्। तस्मिन् विषये तत्र व्यतीक्षादिषु दोषः, तत्र व्यतीक्षादिषु अत्र दोषः भवति। सिद्धं तु प्रकृते स्त्रीग्रहणे णच ग्रहणं णिच ग्रहणं च। यदा स्त्रीग्रहणम् अत्र सिद्धं भवति, स्त्रीग्रहणे प्रकृते स्त्रीग्रहणे णच ग्रहणं णिच ग्रहणं च सिद्धं भवति इति भाष्यकारः कथयति। अग्रे तत्र उच्यते उत्तरार्थमेव तर्हि, उत्तरार्थमेव एतस्य सूत्रस्य आवश्यकता सर्वेभ्यः इति शब्दस्य आवश्यकता वर्तते। अविधौ भावे इनो तो सर्वेभ्यः स्यात् तेन सांराविणम् इत्यपि भवति। भाष्यकारः कथयति यत् भवता एतत् प्रयोजनं दत्तं तद् प्रयोजनं न भवितुमर्हति एतस्य, एतदपि नास्ति प्रयोजनं। वक्ष्यत्येतत् अविधौ भावग्रहणं नपुंसके निवृत्त्यार्थम्। अविधि विषये भावग्रहणं कर्तव्यं कथं नपुंसके प्रत्ययानां निवृत्त्यर्थम्। पृथक् तु ग्रहणं बाधक बाधनार्थं न तु ल्युट्। पृथक् ग्रहणं तु बाधक बाधनार्थं तेन ल्युट् अत्र न भवति। तर्हि अग्रे भिन्नं प्रयोजनं प्रस्तौति भाष्यकारः। इदं तर्हि प्रयोजनं प्रत्याश्रयः प्रकृत्याश्रयः यः अपवादः तस्य बाधनं यथा स्यात् अर्थाश्रयः वादः तस्य बाधनं न भवेत्। यतो हि अत्र बाधनं द्विविधं, प्रकृत्याश्रयः अर्थाश्रयश्च। तत्र प्रकृत्याश्रयः अपवादः तस्य बाधनं भवेत्, अर्थाश्रयः अपवादः तस्य बाधनं न भवेत् इति कृत्वा अत्र सर्वग्रहणं करोति। यथा एकातिलोच् श्रुतिः द्वे श्रुतिः अत्र घय अनुक्रमणम् अच अप विषये वर्तते। यथा अच इत्यस्य प्राप्तिः यत्र अप इत्यस्य प्राप्तिः तत्र विषये अत्र घय भवति। अवचने स्त्री प्रत्ययानामपि अबाध विज्ञानम्। अवचने अत्र न स्यात् एवं रूपेण तथि स्त्री प्रत्ययानामपि अबाध विज्ञानं तस्य अबाधः तेषामपि उपस्थितिः स्यात् इति अग्रे एतद् वार्तिकं तत्र कथयिष्यति वार्तिककारः इति कृत्वा अत्र तन्न अत्र वक्तव्यं भवति। अग्रे तत्र उच्यते घायानुक्रमणम् अजब विषये इत्यपि वार्तिकम् अस्ति। घायानुक्रमणम् अजब विषये इति वक्तव्यम् इति वार्तिकम् अत्र आगतम्, यस्य चर्चा पूर्वं संजाता। अवचने स्त्री प्रत्यानामपि अपवाद विज्ञान अनुच्यमाने हे तस्मिन् स्त्री प्रत्यानामपि अबाधोऽयं विज्ञायत एकातिलोच् श्रुति द्वे श्रुति इति एवं रूपेण अत्र उक्तं वर्तते। अग्रे वार्तिकमस्ति दारजारौ कर्तरि निलुक्च। दारजारौ कर्तरि वक्तव्यौ। दारयन्ति इति दाराः, जारयन्ति इति जाराः। अत्र कर्तरि जरयन्ति इति जाराः। अत्र कर्तरि अत्र घय प्रत्ययः भवति, णिलुक् च भवति। यद् धारयन्ति दाराः जरयन्ति जाराः इत्येवं रूपेण अत्र सिद्ध्यति। अत्र प्रश्नः भवति क्युलुगुधात्वित्यनेन प्रतिषेधः स्थानोद्भावः अत्र जार शब्दः सिद्ध्यति, जरः इति कथं न सिद्ध्यति। अर्थात् अत्र यथा अत्र दार इत्यत्र णिलुकि सति तत्र वृद्धिर् पुनः न घयाश्रया वृद्धिर् न भवति, अतएव तथैव जार शब्दे इति कथं स्यात्, यतो तत्र जर इत्येव भवति। तदा उच्यते अत्र क्युलुगुधातु इति प्रतिषेधात् अथवा स्थानिवत्वाभावः न भवति कदाचित्, तेन अत्र जार शब्दः एवं रूपेण सिद्ध्यति। अग्रे कर्णे वा वक्तव्यो दीर्यन्ते तैः दाराः जीर्यन्ति तैः जाराः इति कर्णे अत्र घय प्रत्यय तेन दाराः जाराः इति भवति।
इत्थम् एतत्सूत्रस्य व्याख्यानं सम्पन्नम्। अग्रे सूत्रं वर्तते इङश्च। इङश्च इति सूत्रस्य तात्पर्यमस्ति तत्र पूर्वं काशिकाग्रन्थे इङ् धातोः घञ् प्रत्ययः भवति। अत्र अयं घञ् प्रत्ययः अच् प्रत्ययस्य अपवादः भवति। अतः अत्र अवादत्वात् अच् प्रत्ययं प्रबाध्य अनेन तत्र घञ् प्रत्ययः विधीयते। उपेत्यस्मात् अधीयते इति अपादाने घञ् प्रत्ययः। एवं अत्र एरच् इति सूत्रेण अच् इति प्रत्ययस्य प्राप्तिर्भवति। तम् अपादत्वात् प्रबाद्य अनेन सूत्रेण अत्र घञ् प्रत्ययः भवति। अतएव अचोपबाधः अध्याय उपेत्यस्मात् अधीते इति उपाध्यायः। अपादानि स्त्रियाम् उपसंख्यानं तदन्ताच्च वा ङीष् इत्यपि वार्तिकं वर्तते। तो स्त्रियाम् उपसंख्यानं तदन्त वा ङीष् उपाध्याय इति भवति। उपाध्याय इति श्रीवायुवर्ण निवृत्तेषु श्री धातु। तो श्री धातोः अत्रापि घञ् प्रत्ययः भवति। तेन तस्य अर्थः श्रीते इति शारः वायु, श्रीयते इति शारः वर्णः, श्रीयते इति शारः निवृत्तम् इति अर्थत्रयेषु श्री धातोः घञ् प्रत्ययः शारः वायुः, शारः वर्णः, शारः निवृत्तम् इति एते अर्थात्र उक्ताः वर्तन्ते। गौरीव आकृतनिशारः इत्यपि प्रयोगः भवति। प्रायेण शिशिरे कृशः एवं विचारः काशिकाग्रन्थे अत्र आगतः। एतस्मिन् विषये भाष्यकारः किं प्रस्तौति, किं कथनं भाष्यकारस्य वर्तते तावत् वयं विचारयामः। इङश्चेत्यपादाने स्त्रियाम् उपसंख्यानं तदन्ताच्च वा ङीष्। अर्थात् इङश्च इति सूत्रेण अपादाने कारके स्त्रियाम् उपसंख्यानं कर्तव्यं। तदन्ताच्च अत्र विकल्पेन ङीष् प्रत्ययोऽपि कथनीयः। उपेत्य अस्मात् उपेत्याधीयते अस्याः इति अत्र उपाध्यायी उपाध्याय इति द्विधं रूपं भवति इति मत्वा अत्र एतादृशः विचारः आगतः। एवं द्वितीयं वार्तिकं वर्तते श्रीवायुवर्ण निवृत्तेषु। श्री इत्यस्मात् वायुवर्ण निवृत्तेषु अर्थेषु घञ् प्रत्ययः कथनीयः भवति। श्रीते इति शारः वायु, श्रीते इति शारः वर्णः। गौरीव आकृतनिशारः प्रायेण शिशिरे कृशः एवं अत्र प्रयोगः एते अत्र वर्तते। अकृतनिशारः इत्यस्य वर्तते अकृतच्छादनः, यस्य आच्छादनं न वर्तते। तो एवं रूपेण भाष्येऽपि एतस्य सूत्रस्य विचारः आगतः। अग्रे सूत्रं वर्तते समिमुष्टौ। समिमुष्टौ इति सूत्रस्य किं तात्पर्यं, कीदृशः विचारः अत्र आगतः इति विषये तावत् पूर्वं काशिकाग्रन्थं वयं पश्यामः। काशिकाग्रन्थे कीदृशं प्रतिपादनं वर्तते। तत्र समिमुष्टौ इति विषये कार्य तत्र कथयति काशिकाकारः। ग्रह इत्येव अर्थात् उदिग्रह इत्यस्मात् सूत्रात् अत्र ग्रह इति धातोः अत्र अनुवर्तनं वर्तते। तेन समि उपपदे ग्रह धातोः घञ् प्रत्ययः भवति। मुष्टि विषयश्चेत् धात्वर्थः भवति। मुष्टिः अंगुली सन्निवेशः मुष्टिः कथ्यते। यथा मुष्टिका इति वक्तुं शक्यते। तो अत्र अंगुलीनां तत्र सन्निवेशः भवति। तो मुष्टिः अंगुलीसन्निवेशः। अहो अहो मल्लस्य संग्रहः, अहो मुष्टिकस्य संग्रहः। तो दृढ़ मुष्टिता इति अत्र अहो मल्लस्य संग्रहः, अहो मुष्टिकस्य संग्रहः इति तस्य अर्थः भवति। मुष्टौ इति संग्रहो धान्यस्य। तत्र मुष्टि इत्यर्थः भावे अत्र अच् प्रत्ययः भवति, अप प्रत्ययः भवति। तत्र संग्रहः वा धान्यस्य इति एवं रूपेण स्यात्। इत्थम् एतस्य सूत्रस्य विषये अत्र काशिकाग्रन्थे विचारः वर्तते। अत्र भाष्यकारः अपि समिमुष्टौ इति सूत्रस्य विषये स्वीयं विचारं प्रस्तौति। समिमुष्टौ इत्यनर्थकं वचनं परिमाणाख्यायाम् इति सिद्धत्वात्। अर्थात् समिमुष्टौ इति सूत्रस्य आवश्यकता एव नास्ति। यतोहि पूर्वं सूत्रं यद् वर्तते परिमाणाख्यायां सर्वेभ्यः अत्र मुष्टिः अपि हस्तपरिमाणरूपम् एव वर्तते इति कृत्वा
अत्र समुष्टौ इत्यत्र सूत्रमेव अनर्थकं भवति परिमाणाख्यायाम् इत्येव सिद्धत्वात्। समुष्टौ इति वचनम् अनर्थकं किं कारणं परिमाणाख्यायाम् इति सिद्धत्वात् परिमाणाख्यायां सर्वेभ्यः इत्यनेनैव अत्र घः प्रत्ययः स्यात् पृथक्तया समुष्टौ इति सूत्रं न करणीयं वा इति प्रश्नः। समाधानं भाष्यकारः प्रस्तौति अपरिमाणार्थं तु अर्थात अपरिमाणार्थः अयम् आरम्भः यत्र परिमाणार्थः न वर्तते तत्र विषये तत्सूत्रस्य आवश्यकता वर्तते। यथा मल्लस्य संग्रहः मुष्टिकस्य संग्रहः, अत्र मल्लस्य संग्रहः दृढमुष्टिता अनेन भवति, मुष्टिकस्य इति मुष्टौ कुशलः इति तात्पर्यम्। एवं उद्ग्राव निग्रावौ च छन्दसि स्रगुद्यमन निपातनयोरर्थयोः एवमेव तत् उत्पूर्वग्रह धातोः निपूर्वग्रह धातोः उद्ग्रावः निग्रावः इत्यौ प्रयोगो सिद्धता। अत्र उत्पूर्वग्रह धातोः अत्र घः प्रत्ययः हृगृहोर्भश्छन्दसि सूत्रेण तत्र ह स्थाने इति भावः तेन उद्ग्रावः निग्रावः इति सिद्ध्यति इति वक्तव्यौ। स्रगुद्यमन निपातनयोः अर्थयोः, अत्र स्रग उद्यमन अर्थे तस्य इनयोः अर्थयोः निपातनं भवति। उद्ग्रावं च निग्रावं च ब्रह्म देवा अविवृधन् इति वैदिक प्रयोगः अत्र वर्तते। तो एवं रूपेण एतेषां सूत्राणां व्याख्यानम् अतीव शोभनतया भगवता भाष्यकारेण विहितम्। अद्य अत्रै विरम्यते। पुनः आगामिनि दिने एतस् विषये वयं चर्चां करिष्यामः। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।